त्रयोविंशत्यधिकशततमं सोपानं प्रति स्वागतम्। इयमस्मि दुर्गप्रिया भवन्तम् अभिवादये। प्रधानवार्ताः। चन्द्रयानं तृतीयम् इत्यस्मै सर्वोच्च बहुमतिः। पश्चिमेष्या युद्धेन आविश्यं जनजीवनं दुष्करम्। मरणसंख्या उपचतुस्सहस्रम्। AI विकासः मन्दगत्या करणीयः। पोप् लियो महाभागः। छात्राः वीथिशुनकेभ्यः भयं विना विद्यालयं गन्तुं शक्यन्ते। प्रश्नपत्रशोधनं प्रमुखानां परीक्षाणां प्रश्नपत्राणां सुरक्षां सेनायै प्रदास्यति। वार्ताः विस्तरेण। चन्द्रयानं तृतीयम् इत्यस्मै सर्वोच्च बहुमतिः। चन्द्रयानं तृतीयं 23-2000तमे वर्षे चन्द्रोपरितलम् अवतीर्णम्। बहिराकाशमण्डले अभिमानोपलब्धिं प्रापितवत् चन्द्रयानं 3 पुनरपि विश्वप्रशस्तिम् अवाप्यते। अमेरिकन् इन्स्टिट्यूट् आफ् एरोनॉटिक्स् एण्ड् एस्ट्रोनॉटिक्स् इत्यस्मात् बहिराकाशक्षेत्रे दीयमानः सर्वोन्नतबहुमतिः गोदार्ड् एस्ट्रोनॉटिक्स् पुरस्कारः चन्द्रयानं तृतीयाय लभ्यते। गुरुवासरे वाशिङ्ग्टन् DC इत्यत्र प्रौढगम्भीर कार्यक्रमे अमेरिकायां भारतस्य स्थानपतिः विनय् क्वात्रा नामकः ISRO संस्थायै पुरस्कारं स्वीकृतवान्। चन्द्रोपग्रहस्य दक्षिणध्रुवे पेडकावतरणं कारितवत् प्रथमराष्ट्रं भवति भारतम्। 23-2000तमे वर्षे चन्द्रयानं 3 दौत्यस्य विक्रम नामकं पेडकं चन्द्रोपरितले मृदुपतनं कृत्वा चन्द्रमधिकृत्य बहुव्यः वैज्ञानिकसूचना सङ्कलितवत्। पश्चिमेष्या युद्धेन आविश्यं जनजीवनं दुष्करम्। मरणसंख्या उपचतुस्सहस्रम्। US इरानयोः युद्धेन बृहत् क्लेशः आविश्यम् अनुभूयते। उपचतुस्सहस्रं जनाः हताः इति मन्यते। तेषु उप-2000 सामान्यजनाः भवन्ति। US राष्ट्रस्य 13 सैनिकाश्च मृताः। एकम् अवलोकनं शृणुमः। अस्मिन् वर्षे फेब्रुवरी 28तमे दिनाङ्के US इस्रायेलः च मिलित्वा इरानं विरुध्य कृतेन आक्रमणेन पश्चिमेष्या युद्धभूमिरभवत्। प्रत्याक्रमणस्य अंशतया US राष्ट्रस्य सेनानिलयस्थानि गल्फ राष्ट्राणि विरुध्य इरानेन ड्रोन् मिसैल आक्रमणानि विधत्तानि। हॉर्मुस् समुद्रसङ्कोचः पिहितश्च। अनेन गल्फ राष्ट्रेभ्यः विश्वस्य विविध राष्ट्राणि प्रति तैल उर्वरकादीनाम् असंस्कृतवस्तूनां गमनं दुस्साध्यं जातम्। विविध राष्ट्रेषु तैलेन्धनस्य उर्वरकानाम् इतर अवश्यवस्तूनां च दौर्लभ्यम् अभवत्। एतत्तु जनजीवनं सङ्कटकरं कृतम्। युद्धपरिसमाप्त्यै खत्तरे पाकिस्ताने च बहुवारं शान्तिचर्चाः सम्पन्नाः अपि कदाचित् इरानस्य कदाचित् USस्य च निर्बन्धशीलेन चर्चाः विफलाः अभवन्। किन्तु युद्धस्य शाश्वत विरामाय हितैषिणां लोकराष्ट्राणां सम्मर्दः अनुवर्तते च। AI विकासः मन्दगत्या करणीयः। पोप् लियो महाभागः। कृत्रिमबुद्धे विकासेषु किञ्चित् मन्दगतिः करणीया इति पोप् लियो महाभागेन आहूतम्। अस्याः प्रौद्योगिकविद्यायाः वर्धनं नैतिक-राजनैतिक-सामाजिकस्तरेषु दुष्प्रभावान् जनयेत् इति आशङ्का तेन प्रकटीकृता। AI तन्त्रज्ञानस्य अनियन्त्रितविकासः, वर्धमानः विश्वसङ्घर्षः, युद्धसंस्कृतिः च इत्येतायाः विरुध्य तेन लेखमाध्यमेन तीव्रं प्रबोधनं प्रदत्तम्। समाजे विभजनं वर्धयितुं, हिंसां प्रज्वालयितुं च कारणभूतायाः अस्याः कृत्रिमबुद्धेः विकासवेगः मन्दं कर्तुं सः प्रौद्योगिकसंस्थाः, प्रशासनानि च प्रबोधयेत्। छात्राः वीथिशुनकेभ्यः भयं विना विद्यालयं गन्तुं शक्यन्ते। वीथिषु अटनं कुर्वद्भ्यः आक्रमणकारिभ्यः शुनकेभ्यः छात्राः बहुवारं दंशनम् अनुभूतवन्तः। विषयमधिकृत्य बहुवारं चर्चाः कृताः। सफलता न अभवत्। किन्तु भारतस्य सर्वोच्चन्यायालयस्य आदेशेन सर्वे तुष्टाः भवन्ति इदानीम्। वीथिषु अटनं कुर्वतः विषबाधिताः, शमनरहिताः, व्याधियुक्ताः च अनाथशुनकाः दयावदाय अर्हाः इति भारतस्य सर्वोच्चन्यायालयेन आदिष्टम्। ते मानवजीवनाय सुरक्षायै च भीषाकारिणः तर्हि निर्दिष्टप्रक्रमान् परिपाल्य नियमानुसारं तान् हन्तुं सर्वोच्चन्यायालयेन अनुज्ञा दत्ता।
प्रश्नपत्रचोरण विवादात् परं देशस्य प्रमुखानां परीक्षाणां प्रश्नपत्राणां सुरक्षादायित्वं सेनायै प्रदातुं सर्वकारेण क्रियते। प्रधानमन्त्रिणः निर्देशानुसारम् इयं प्रक्रिया आरब्धा। नीट यूजी परीक्षायाः प्रश्नपत्रचोरणविषये रक्षामन्त्रिणः राजनाथ सिंहस्य आवासगृहे एकं महत्वपूर्णम् उपवेशनं सम्पन्नम्। अनेन सह नीट इत्याद्यानां प्रमुखानां अखिल भारतीय परीक्षाणां सुरक्षादायित्वं सेनायै समर्पयिष्यते। इयं कल्पितकार्यावलिः नीट प्रश्नपत्रचोरणस्य पृष्ठभूमौ आगता। सम्प्रति वार्तायाः 24-अधिकशततमं सोपानम् अत्र सम्पद्यते। अधिकवार्तायै अस्माकं जालपुटं सन्दृश्यताम्। पुटसङ्केतः www.samprativarta.in। शुभं भूयात्।